तत्र भवमुनिभिरार्जितम् कीर्तिरार्जिता यस्य प्रणयनाद् व्यासभास कालिदास बाणमुख्य कविभिः स्थानमूर्जितम् नैव जानते भारतीय संस्कृतिं सनातनाभिधाम्बरां जयतु संस्कृतम् संस्कृतिस्तथा संस्कृतस्य संस्कृतेश्च प्रणयनाच्च मनुकुलम् जयतु संस्कृतम् जयतु मनुकुलम् जयतु जयतु संस्कृतं जयतु जयतु मनुकुलम् जयतु जयतु संस्कृतं जयतु जयतु मनुकुलम्। नमस्ते, हरे कृष्ण। हरे कृष्ण। हरे कृष्ण माता जी। हरे कृष्ण। बालकः षड्वादने उत्तिष्ठति। बालकः अष्टवादने विद्यालयं गच्छति। बालकः एकवादने गृहम् आगच्छति। बालकः पञ्चवादने क्रीडति। बालकः अष्टवादने निद्रां करोति। बालकः षड्वादने उत्तिष्ठति। बालकः कदा उत्तिष्ठति? बालकः षड्वादने उत्तिष्ठ। बालकः अष्टवादने विद्यालयं गच्छति। बालकः कदा विद्यालयं गच्छति? उत्तरं बालकः अष्टवादने विद्यालयं गच्छति। बालकः एकवादने गृहम् आगच्छति। बालकः कदा गृहम् आगच्छति? बालकः एकवादने गृहम् आगच्छति। बालकः पञ्चवादने क्रीडति। बालकः कदा क्रीडति? बालकः पञ्चवादने क्रीडति। उत्तमम्। बालकः अष्टवादने निद्रां करोति। बालकः कदा निद्रां करोति? बालकः अष्टवादने निद्रां करोति। सम्यक्। कदा स्पष्टं? कदा जनकः पुनतर भगिनी दिनचर्यां वदति वा? मम दिनचर्या मम दिनचर्या अहं षड्वादने उत्तिष्ठति। बालकः उत्तिष्ठति। अहम् उत्तिष्ठामि। उत्तमम्। मम पुनः सप्तवादने अहं षड्वादने उत्तिष्ठामि। पुनः अहं षड्वादने उत्तिष्ठामि। अहं सप्तवादने भोजनं पचामि। उत्तमम्। पचामि। अहं नववादने जपा करोति। अहं 10 वादने कार्यालयं गच्छामि। उत्तमम्। अहं 6 वादने सायंकाले 6 वादने गृहम् आगच्छामि। अहं 7 वादने संध्या आरती करोमि। अहं 9 वादने भोजनं करोमि। अहं 10 वादने निद्रां करोमि। उत्तमं। सम्यक्। बहु उत्तमं। डिम्पल भगिनी नमस्ते, हरे कृष्ण। अस्ति वा? वदतु। मम दिनचर्या
अहम पंचवादने उत्तिष्ठति। हाँ, उत्तिष्ठामि। अहम पंचवादने उत्तिष्ठामि। अहम सप्तवादने भोजनं पचामि। अहम नववादने कार्यालयं गच्छामि। अहम त्रिवादने मध्यकाले गृहम् गच्छामि। अहम षष्ठवादने सन्ध्याकाले क्रीडामि। अहम अष्टवादने सन्ध्याकाले भोजनं पचामि। अहम दशवादने शयन निद्रां करोमि। उत्तमं। मम दिनचर्या। अन्य कोऽपि वक्तुमिच्छति वा? जनकराजदास प्रभुजी, उमेश प्रभुजी, जयंती अहं श्रीकृष्ण। अहं सप्तवादने उत्तिष्ठामि। अष्टवादने कार्यालयं गच्छति। अहं मध्याह्न काले एकवादने भोजनं गृह्णामि और भोजनं करोमि। सम्यक्। भोजनं करोमि। अहं सायंकाले षड्वादने गृहम् आगच्छति। अहं सप्तवादने आरति करोति। अहं सायंकाले 10 वादने निद्रां करोति। उत्तमं, सम्यक्। उमेश महोदय, अहं सप्तवादने दूरदर्शनं पश्यामि। भवान् कदा दूरदर्शनं पश्यति? अहं सायंकाले 8 वादने दूरदर्शनं पश्यामि। अहं 9 वादने कार्यालयं गच्छामि। भवान् कदा कार्यालयं गच्छति? अहं 8 वादने कार्यालयं गच्छामि। सम्यक्। पूर्णतारा भगिनी, अहं 6 वादने मन्दिरं गच्छामि। भवती कदा मन्दिरं गच्छति? अहं शनिवासरे सायंकाले 5 वादने मन्दिरं गच्छामि। सम्यक्। डिम्पल भगिनी, अहं 7 वादने पचामि। भवती कदा पचति? अहम 8 वादने पचामि। सम्यक्। एवं परस्परं भाषणं करोति वा? पूर्णतारा भगिनी, डिम्पल भगिनी, कदा उपयुज्य प्रश्नः उत्तरं। भवती कदा मन्दिरं गच्छति? अहं सन्ध्याकाल 5 वादने मन्दिरं गच्छामि। भवती कार्यालयं अहं कार्यालयं 10 वादने गच्छामि। भवती कार्यालयं कदा गच्छामि? अहम 9 वादने कार्यालयं गच्छामि। उत्तमं, सम्यक्। उमेश महोदय, डिम्पल भगिनी। डिम्पल भगिनी, प्रश्न। भवान् कदा पचति? अहं 7 वादने पचति। उमेश महोदय, पचति वा? भोजनं पचति वा? न पचति वा? न पचति। सम्यक्। भोजनं करोति। अहं 8 वादने भोजनं करोति। भवती कदा भोजनं करोति? अहम 2 वादने भोजनं करोति। 2 वादने भोजनं करोमि। सम्यक्। उत्तमम्। उमेश महोदय, जनकराजदास प्रभुजी अस्ति वा? जनकराजदास प्रभुजी भगिनी अस्ति वा? कः अस्ति? भगिनी अस्ति। उमेश महोदय, भगिनी अस्ति अत्र, वदतु। अहं 8 वादने कार्यालयं गच्छति। भवती कदा कार्यालयं गच्छति?
अहं सप्तवादने कार्यालयं गच्छति। भवतः कदा मन्दिरं गच्छति? बालकः भवान् कदा मन्दिरं गच्छति? अ- अहम् 8 वादने मन्दिरं गच्छति। भवती गच्छामि। बालकः गच्छति, अहं गच्छामि। अहम् 8 वादने मन्दिरं गच्छामि। भवती कदा भोजनं पचति? अहं 6:30 भोजनं पचामि। प्रश्नः भगिनी? भगिनी प्रश्नः? आम् माताजि। भवतः भवान् कदा जपं करोति? उत्तमम्। कदा? जपं करोति। जपं अहम् 4:30 वादने जपा करोमि। सम्यक्। उत्तमं। करोमि। उत्तमं। कदा उपयुज्य प्रश्नः उत्तरम्। स्पष्टम्? 1 वादने, 2 वादने, 3 वादने, 4 वादने, 5 वादने, 6 वादने, सोमवासरे, मङ्गलवासरे, बुधवासरे, गुरुवासरे, प्रातःकाले, मध्याह्नकाले, सायंकाले, रात्रिकाले, जनवरी मासे, फेब्रुवरी मासे, मार्च मासे, वैशाख मासे, चैत्र मासे, श्रावण मासे। लेखनी अस्ति, हस्तः अस्ति। लेखनी पतति। लेखनी हस्ततः पतति। लेखनी हस्ततः पतति। लेखनी हस्ततः पतति। चमसः अस्ति, चषकः अस्ति। चमसः पतति। चमसः चषकतः पतति। चमसः चषकतः पतति। हस्तः हस्ततः, चषकः चषकतः। चमसः अस्ति, कंसः अस्ति। चमसः पतति। चमसः कंसतः पतति। चायमस्ति, चायं कंसतः पतति। सम्यक्? हस्तः हस्ततः, चषकः चषकतः, स्यूतः स्यूतः स्यूततः, धनस्यूतः वदतु। धनस्यूतः धनस्यूतः धनस्यूततः। हस्तः हस्तः हस्ततः चषकः चषकतः वृक्षः वृक्षतः जनकः जनकः जनकतः सम्यक्। जनकः जनकतः। बालकः बालकः बालकतः बालकः बालकतः। बालकः बालकः बालकतः। सम्यक्। बालकः बालकतः वदतु। बालकः बालकतः पुत्रः पुत्रः पुत्रतः पुत्रः पुत्रतः। विद्यालयः विद्यालयतः कार्यालयः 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 कार्यालयतः। कार्यालयः कार्यालयतः। सम्यक्। उत्तमम्। डिम्पल् भगिनी, बालकः
बालकः बालकतः हस्तः हस्तः हस्ततः स्यूतः स्यूतः स्यूततः विद्यालयः विद्यालयः विद्यालयतः कार्यालयः कार्यालयः कार्यालयतः भगिनी जनकरास भगिनी अस्ति वा आम आम चषकः चषकः चषकतः चमसः चमसः चमसतः आसन्दः आसन्दः आसन्दतः बालकः बालकः बालकतः स्यूतः स्यूतः स्यूततः विद्यालयः सम्यक् विद्यालयः विद्यालयतः आपणः आपणः आपणतः उत्तमं सम्यक् पूर्णतारा भगिनी हस्तः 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 हस्ततः हस्ततः स्यूतः स्यूतः स्यूततः सम्यक् चषकः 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 कतः सम्यक् उत्तमं पुनः चषकः चषकः चषकतः उत्तमं चमसः चमसः चमसतः कंसः कंसः कंसतः आसन्दः आसन्दः आसन्दतः उत्तमं सम्यक् कार्यालयः कार्यालयः कार्यालयतः सम्यक् उत्तमं भगिनि आपणः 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 तः पुनः आपणः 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 तः चषकः चषकः चषकतः आपणः आपणः आपणतः सम्यक् उत्तमम् उमेश महोदय बालकः बालकतः बालकः बालकतः बालकतः पदद्वयम् बालकः बालकतः बालकतः बालक बालकतः पुत्रः पुत्रः पुत्रतः स्यूतः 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 स्यूत स्यूततः हस्तः हस्तः हस्ततः चषकः चषकः चषकतः विद्यालयः विद्यालयः विद्यालयतः सम्यक् उत्तमं हस्तः हस्ततः स्यूतः स्यूततः विद्यालयः विद्यालयतः चमसः अस्ति स्थालिका अस्ति चमसः पतति चमसः स्थालिकातः पतति चमसः स्थालिकातः पतति उपनेत्रमस्ति पेटिका अस्ति अहम् उपनेत्रं स्वीकरोमि अहम् उपनेत्रं स्वीकरोमि अहं पेटिकातः उपनेत्रं स्वीकरोमि अहं पेटिकातः उपनेत्रं स्वीकरोमि कपाटिका अस्ति वस्त्रमस्ति अहं वस्त्रं स्वीकरोमि अहं कपाटिकातः वस्त्रं स्वीकरोमि अहं कपाटिकातः वस्त्रं स्वीकरोमि कपाटिका कपाटिकातः कपाटिका कपाटिकातः पेटिका पेटिकातः पेटिका पेटिकातः स्थालिका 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 स्थालिकातः स्थालिकातः बालिका बालिका बालिकातः मापिका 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 मापिकातः मापिकातः वाटिका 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 वाटिकातः वाटिकातः सम्यक् उत्तमम् उमेश महोदय महिला महिला महिलातः गायिका गायिका गायिकातः अध्यापिका
अध्यापिका अध्यापिका अध्यापिकातः अध्यापिकातः स्थालिका स्थालिका स्थालिकातः सम्यक् उत्तमं पूर्णतारा भगिनी मापिका मापिका मापिकातः कपाटिका कपाटिका कपाटिकातः पेटिका पेटिका पेटिकातः उत्पीठिका उत्पीठिका उत्पीठिकातः वाटिका वाटिका वाटिकातः उत्तमं भगिनी भगिनी भवत्याः नाम मम नाम लीलाविलासिनी देवीदासी माताजि। लीला भगिनी वदामि चेत् सम्यक् वा आं माताजि। उत्तमम् अस्तु वदतु कपाटिका कपाटिका कपाटिकातः उत्पीठिका उत्पीठिका उत्पीठिकातः वाटिका वाटिका वाटिकातः अयोध्या अयोध्या अयोध्यातः उत्तमं डिम्पल भगिनी स्थालिका डिम्पल भगिनी अस्ति वा हरे कृष्ण भगिनी स्थालिका स्थालिका स्थालिकातः स्थालिका स्थालिका स्थालिकातः ध्वनिः आगच्छति वा स्थालिका स्थालिका स्थालिकातः वाटिका वाटिका वाटिकातः पेटिका पेटिका पेटिकातः कपाटिका कपाटिका कपाटिकातः उत्पीठिका उत्पेटिका उत्पेटिकातः उत्पीठिका उत्पेटिका पीठिका उत्पेठिकातः पीठिका उत्पीठिका उत्पे पे तेन पी उत्पीठिका तः उत्पीठिका तः उत्पेटिका उत्पेटिकातः सम्यक् उत्तमं बालिका बालिकातः बालकः बालकतः बालिका बालिकातः बालिकातः सम्यक् उत्तमम् कूपी अस्ति जलमस्ति जलं पतति जलं कूपीतः पतति जलं कूपीतः पतति पतति सम्यक् लेखनी अस्ति मशी अस्ति मशी पतति मशी लेखनीतः पतति मशी मशी लेखनीतः पतति सम्यक् दर्वी अस्ति भोजनम् अस्ति भोजनं पतति भोजनं दर्वीतः पतति भोजनं दर्वीतः पतति पतति कूपी कूपीतः कूपी कूपीतः लेखनी लेखनी लेखनीतः लेखनी लेखनीतः दर्वी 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 दर्वीतः नदी नदी नदीतः नदीतः काशी काशी काशीतः लेखनी लेखनी लेखनीतः लेखनीतः अंकनी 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 अंकनीतः सम्यक् उत्तमं पूर्णतारा भगिनी कूपी कूपी अस्ति जलं वाक्यं न पदं कूपी कूपीतः कूपी कूपीतः दूरवाणी दूरवाणी दूरवाणीतः नदी नदी नदीतः सम्यक् उमेश महोदय लेखनी लेखनी लेखनीतः दर्वी दर्वी दर्वीतः द्रोणी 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 द्रोणीतः सम्यक् डिम्पल भगिनी कूपी लीला भगिनी कूपी कूपी कूपीतः नदी नदी नदीतः काशी काशी काशीतः सम्यक् उत्तमं बालकः बालकतः बालिका बालिकातः जननी
जननीतः। इदानीं किमस्ति? किमस्ति? पुस्तकम्। लेखनी अस्ति, पुस्तकम् अस्ति। पुस्तकं लेखनी पतति, लेखनी पुस्तकतः पतति, लेखनी पुस्तकतः पतति, पुस्तकं पुस्तकतः। सोपानम् अस्ति, सोपानम्, सोपानम् अस्ति, बालकः पतति, बालकः सोपानतः पतति, बालकः सोपानतः तः अस्ति। पतति। सम्यक्, उत्तमम्। पुस्तकं पुस्तकतः वदतु। पुस्तकं पुस्तकतः। पुस्तकतः। सोपानं सोपानतः। सोपानतः। चित्रं चित्रं चित्रतः। फलं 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 फलतः। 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 सम्यक्। वनं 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 तः। गृहं गृहं गृहतः। गृहतः। नगरं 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 नगरतः। सम्यक्, उत्तमं। नगरं नगरतः, वनं वनतः, गृहं गृहतः। पुण्यतारा भगिनी। पुस्तकं पुस्तकं पुस्तकतः। उत्तमं। गृहं गृहं गृहतः। वनं वनं वनतः। फलं फलतः। पुनः फलतः। सम्यक्। वस्त्रं वस्त्रतः। सम्यक्। उमेश महोदय। गृहं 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 गृहतः गृहतः। सम्यक्। मन्दिरं मन्दिरं मन्दिरतः। नगरं नगरं नगरतः। सम्यक्, उत्तमं। डिम्पल् भगिनी। वनं लीला भगिनी। वनं वनं वनतः। कार्यानं कार्यानं कार्यानतः। विमानं विमानं विमानतः। रेल्यानं रेलयानं रेलयानतः। बसयानं बसयानं बसयानतः। नगरं नगरं नगरतः। गृहं गृहं गृहतः। सम्यक्, उत्तमं। बालकः बालकतः, गृहं बालिका बालिकातः, जननी जननीतः, पुस्तकं पुस्तकतः। स्पष्टं? बालकः अस्तु। बालकः गृहे अस्ति, उपाहारगृहं गच्छति। बालकः गृहतः उपाहारगृहं गच्छति। वदतु। बालकः गृहतः गृहतः उपहार गृहतः गृहं गच्छति। गृहं गच्छति। बालकः उपाहारगृहे अस्ति, आपणं गच्छति। वाक्यं। बालकः उपाहार गृहमस्ति, आपणं। बालकः उपाहारगृहतः आपणं गच्छति। बालकः उपाहार गृहतः आपणं गच्छति। सम्यक्। आपणः कार्यालयः। बालकः आपणतः कार्यालयं गच्छति। उत्तमं। कार्यालयः वित्तकोशः। बालकः कार्यालयतः
वित्तकोश कोश कोशां गच्छति। सम्यक् बालकः कार्यालयतः वित्तकोशं गच्छति। वित्तकोशः शाला। बालकः वित्तकोशतः शालां सम्यक् गच्छति। शालां गच्छति। शाला देवालयः। बालकः शालातः देवालयं गच्छति। उत्तमं। देवालयः वाटिका। बालकः देवालयतः वाटिकां गच्छति। वाटिका गृहम्। बालक वाटिकातः बालकः वाटिकातः सम्यक् वाटिकातः गृहं गच्छति आगच्छति। आगच्छति। उत्तमं। सम्यक् भगिनि, उत्तमं। लीला भगिनी वदतु। गृहम् उपाहारगृहं। बालकः बालकः गृहतः उपाहारगृहं गच्छति। बालकः उपाहारगृहंतः आपणं गच्छति। एकनिमिषं। बालक- गृहं गृहतः वदतु। गृहं गृहतः उपाहारगृहम् उपहारगृहतः। वदतु। बालकः उपकारगृहतः आपणं गच्छति। बालकः आपणतः कार्यालयं गच्छति। बालकः कार्यालयतः वित्तकोशं गच्छति। बालकः वित्तकोशतः शालां गच्छति। बालकः शालातः शालातः बालिका बालिकातः। बालकः शालातः देवालयं गच्छति। बालकः देवालयतः वाटिकां गच्छति। बालकः वाटिकातः गृहं गच्छति। सम्यक्, उत्तमम्। उमेश महोदय। बालिका गृहतः उपहारगृहं गच्छति। बालिका गृहतः आपणं गच्छति। बालिका आपणतः कार्यालयं गच्छति। बालिका कार्यालयतः वित्तकोशं गच्छति। बालिका वित्तकोशतः शालां गच्छति। बालिका शालातः देवालयं गच्छति। बालिका देवालयतः वाटिकां गच्छति। बालिका वाटिकातः गृहम् आगच्छति। सम्यक्, उत्तमम्। बालकः बालकतः, बालिका बालिकातः, जननी जननीतः, पुस्तकं पुस्तकतः। अस्तु। बालकः गच्छति। विद्यालयः कार्यालयः। बालकः विद्यालयं गच्छति। बालकः विद्यालयतः कार्यालयं गच्छति। बालकः विद्यालये अस्ति, गृहं गच्छति। बालकः विद्यालयतः गृहं गच्छति। जनकः कार्यालये अस्ति, गृहं गच्छति। जनकः कार्यालयतः गृहं गच्छति। जननी आपणे अस्ति, गृहं गच्छति। जननी आपणतः गृहं गच्छति। सम्यक्। जननी वाटिकायाम् अस्ति, गृहं गच्छति। जननी वाटिकातः गृहं गच्छति। उत्तमम्। जननी नद्याम् अस्ति, गृहं गच्छति। जननी नद्यातः नदीतः गृहं गच्छति। जननी काश्याम् अस्ति, गृहं गच्छति। जननी
जननी काशीतः गृहं गच्छति। सम्यक्, उत्तमं। जननी वने अस्ति, गृहं गच्छति। जननी वनेतः पुनः जननी जननी वनेतः वनं वनतः। जननी वने अस्ति, गृहं गच्छति। जननी वन। जननी वनतः गृहं गच्छति। जननी मन्दिरे अस्ति, गृहं गच्छति। जननी मंदिरतः गृहं गच्छति। जननी मन्दिरतः गृहं गच्छति। गच्छति। सम्यक्। उमेश महोदय, जनकः गृहम् आगच्छति। जनकः वाटिकायाम् अस्ति, गृहम् आगच्छति। जनकः वाटिकातः गृहम् आगच्छति। जनकः कार्यालये अस्ति, गृहम् आगच्छति। जनकः कार्यालयतः गृहम् आगच्छति। जनकः वित्तकोशे अस्ति, गृहम् आगच्छति। जनकः वित्तकोशतः गृहम् आगच्छति। जनकः वाटिकायाम् अस्ति, गृहम् आगच्छति। जनकः वाटिकातः गृहम् आगच्छति। जनकः देहली नगरे अस्ति, गृहम् आगच्छति। जनकः देहली नगरतः गृहम् आगच्छति। जनकः काश्याम् अस्ति, गृहम् आगच्छति। जनकः काश्यातः गृहम् आगच्छति। जननी जनन्यां, काशी काश्यां। जनकः काशीतः गृहम् आगच्छति। जनकः देहल्याम् अस्ति, गृहम् आगच्छति। जनकः देहल्यातः गृहम् आगच्छति। किं भवति? पूर्णतरा भगिनी वदतु। जनकः देहलीतः गृहम् आगच्छति। जनकः काश्याम् अस्ति, गृहम् आगच्छति। जनकः काशीतः गृहम् आगच्छति। जनकः अयोध्यायाम् अस्ति, गृहम् आगच्छति। जनकः अयोध्यातः गृहम् आगच्छति। सम्यक्, उत्तमं। पूर्णतरा भगिनी। उमेश महोदय, स्पष्टं वा? जनकः नद्याम् अस्ति, गृहम् आगच्छति। जनकः जनकः नदीतः गृहम् आगच्छति। जनकः देहल्याम् अस्ति, गृहम् आगच्छति। जनकः देहलीतः गृहम् आगच्छति। जनकः काश्याम् अस्ति, गृहम् आगच्छति। जनकः काशीतः गृहम् आगच्छति। अवगच्छति किल? सम्यक् अवगच्छति? आम्, अस्ति। जनकः मन्दिरे अस्ति, गृहम् आगच्छति। जनकः मन्दिरतः गृहम् आगच्छति। उत्तमं, सम्यक्। किल भगिनी? सहोदरः गृहम् आगच्छति। सहोदरः वित्तकोशे अस्ति, गृहम् आगच्छति। सहोदरः वित्तकोशतः गृहम् आगच्छति। सहोदरः भोजनालये अस्ति, गृहम् आगच्छति। सहोदरः भोजनालयतः मन्दिरम् आगच्छति। सहोदरः आपणे अस्ति, गृहम् आगच्छति। सहोदरः आपणतः गृहम् आगच्छति। सहोदरः वाटिकायाम् अस्ति, गृहम् आगच्छति। सहोदरः वाटिकातः गृहम् आगच्छति। सहोदरः नद्याम् अस्ति, गृहम् आगच्छति। सहोदरः नदीतः गृहम् आगच्छति। सहोदरः काश्याम् अस्ति, गृहम् आगच्छति। सहोदरः काशीतः गृहम् आगच्छति। सहोदरः अयोध्यायाम् अस्ति, गृहम् आगच्छति। सहोदरः अयोध्यतः गृहम् आगच्छति। सम्यक्। सहोदरः अयोध्यातः
गृहम् Yeah. आगच्छति सहोदरः मुम्बैनगरे अस्ति गृहम् आगच्छति सहोदरः मुम्बैनगरतः गृहम् आगच्छति सहोदरः मन्दिरे अस्ति गृहम् आगच्छति सहोदरः मन्दिरतः गृहम् आगच्छति सम्यक् उत्तमम् वाक्यं वदति वा गृहम् आगच्छति उपयुज्य एव वदतु जनकः गृहम् आगच्छति नो चेत् जनकः विद्यालयतः कार्यालयं गच्छति जनकः कार्यालयतः आपणं गच्छति एवं वदतु पूर्णतरा भगिनी वदति वा वाक्यम् बालकः गृहतः सम्यक् वित्तकोशां गच्छति सम्यक् बालकः गृहतः वित्तकोशं गच्छति उत्तमम् बालकः वित्तकोशतः शालां गच्छति बालकः शालातः मन्दिरं गच्छति बालकः मन्दिरतः काशी गच्छति काशीं गच्छति बालकः काशीतः गृहे आगच्छति गृहम् आगच्छति उत्तमं सम्यक् भगिनि लीला भगिनी अहं गृहतः ग्रन्थालयं गच्छामि अहं वित्तकोशतः मन्दिरं गच्छामि अहं मुम्बैनगरतः काशी गच्छामि अहं कार्यालयतः विद्यालयं गच्छामि सम्यक् उत्तमं भगिनि उमेश महोदय अहं कार्यालयतः मन्दिरं गच्छामि अहं वित्तकोशतः गृहं गच्छामि अहं नदीतः गृहं गच्छामि अहं भोजनालयतः गृहं गच्छामि सम्यक् उत्तमम् अस्तु इदानीम् अहं कपाटिकातः किं किं स्वीकरोमि वदतु अहं वदामि एकवारम् अहं कपाटिकातः वस्त्रं स्वीकरोमि अहं कपाटिकातः आभरणं स्वीकरोमि अहं कपाटिकातः धनं स्वीकरोमि अहं कपाटिकातः पुस्तकं स्वीकरोमि अहं कपाटिकातः लेखनीं स्वीकरोमि वदति वा अहम् उत्पीठिकातः किं किं स्वीकरोमि अहं स्यूततः किं किं स्वीकरोमि अहं गृहतः किं किं स्वीकरोमि एवं वाक्यं वदतु कः वदति का वदति पूर्णतरा वदतु अहं उत्पीठिकातः उत्पीठिका बॉक्स उत्पीठिका एकनिमिषम् उत्पीठिका अहम् उत्पीठिकात् पुस्तकं पेटिका अहम् उत्पीठिकातः लेखनी स्वीकरोमि सम्यक् लेखनीं स्वीकरोति अहम् उत्पीठिकातः पुस्तकं स्वीकरोमि अहम् उत्पीठिकां सङ्गणकं स्वीकरोमि पुनः अहम् उत्पीठिकातः सङ्गणकं स्वीकरोति अहम् उत्पीठिकातः कूपी स्वीकरोति अहम् उत्पीठिकातः कूपीं स्वीकरोमि उत्तमं सम्यक् भगिनि लीला भगिनी
कपाटिकातः, स्यूततः, पुस्तकतः, आसन्दतः, आपणतः। वदतु। अहं स्यूततः पुस्तकं स्वीकरोमि। अहं स्यूततः लेखनीं स्वीकरोमि। अहं स्यूततः मार्जनीं स्वीकरोमि। अहं स्यूततः धनस्यूतः स्वीकरोमि। धनस्यूतः अस्ति, अहं स्वीकरोमि, अहं धनस्यूतं स्वीकरोमि। अहं धनस्यूतं स्वीकरोमि। सम्यक्। अहं वदतु। स्यूततः अहं स्यूततः अङ्कनी स्वीकरोमि। अहं स्यूततः अङ्कनीं अङ्कनीं स्वीकरोमि। उत्तमम्। एवम् अभ्यासं करोति वा? अहं कपाटिकातः, यदा कपाटिकाम् उद्घाटयति चिन्तयतु, अहं कपाटिकातः पुस्तकं स्वीकरोमि, अहं कपाटिकातः वस्त्रं स्वीकरोमि, अहं पेटिकातः उपनेत्रं स्वीकरोमि, अहं पेटिकातः आभरणं स्वीकरोमि। सम्यक्। एवम् अभ्यासं करोतु। लेखनी हस्ततः पतति, चमसः चषकतः पतति, पुष्पं स्थालिकातः पतति, जलं कूपीतः पतति, चित्रं पुस्तकतः पतति। सम्यक्। संशयः अस्ति, प्रश्नः अस्ति वा? नास्ति? स्पष्टं। पूर्णतारा भगिनी इदानीं सम्यक् वदति, बहु उत्तमं, धन्यवादः। अस्तु, शान्तिमन्त्रम् उक्त्वा समापयामः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। मङ्गलवासरे पुनर्मिलामः। धन्यवादः। हरे कृष्ण। धन्यवादः। हरे कृष्ण। धन्यवादः माताजि। धन्यवादः। हरे कृष्ण।